नमस्कार मित्राणि, शुभसन्ध्या। वयं जानीमः एव अस्माकं संस्कृतसाहित्ये यद्यपि बहूनि महाकाव्यानि सन्ति यथा रामायणं, महाभारतं, अश्वघोषस्य बुद्धचरितं, तथापि वयं मुख्यरूपेण पञ्चमहाकाव्यानि एव स्वीकुर्मः। यथा तु वयं जानीमः एव कालिदासस्य महाकाव्यद्वयं, तथैव अन्यम् एकं भवति माघस्य शिशुपालवधम्। अद्य अस्माभिः चर्चा करणीया भवति महाकवि माघस्य एव शिशुपालवधस्य विषये एव। अत्र प्रमुखरूपेण जानीमः महाकवि माघस्य विषये पुनश्च शिशुपालवधस्य संक्षिप्तं परिचयं यावत् परीक्षादृष्ट्या आवश्यकं भवति तावदेव जानीमः एव। इदं सत्रं किं भवति प्रमुखरूपेण अस्माकं यद् एसएसबी परीक्षा भवति तेषां कृते अत्यन्तम् आवश्यकमस्ति। आरएसटी अर्थात् रेगुलर् हैस्कूल् टीचर् निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते अपि किञ्चित् महत्त्वपूर्णं भवति। तेनैव व्याजेन ये खलु संस्कृत बी एड् निमित्तमपि सिद्धतां कुर्वन्ति तेषां कृते उपयोगः भवति। तर्हि आरम्भं कुर्मः एव। ततः पूर्वं भवन्ति यदि नियुक्तिसम्पर्कीयसूचनाः प्राप्तुम् इच्छन्ति तर्हि अचिरात् एव इन्स्टाग्राम् मध्ये संस्कृत मीडियं तत्र फलो कुर्वन्तु। एतस्य PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविष्टुम् अर्हन्ति। टेलिग्राम् लिङ्क् भवन्तः यद् वीडियो अस्ति वीडियो इत्यस्य डिस्क्रिप्शन् तः प्राप्तुं शक्नुवन्ति एव। तर्हि आरम्भं कुर्मः एव। तर्हि पश्यन्तु वास्तविकरूपेण प्रारम्भिकसमये माघस्य विषये जानीमः एव। यतोहि माघद्वारा एव विरचितं भवति अस्माकं शिशुपालवधः, अतः प्रारम्भिकसमये महाकवि माघस्य विषये एव चर्चां कुर्मः। महाकवि माघस्य यदि जन्मवृत्तान्तं पश्यामः, महाकवि माघः भवति एकादशशताब्दी इति तस्य जन्म इति अथवा तस्य समयः इति बहूनां मतं भवति। केषुचित् स्थानेषु भवन्तः सप्तमशताब्दी इत्यपि पश्यन्ति। अतः केवलं महाकवि माघः इति न, बहूनां संस्कृतकवीनाम् एवं किं भवति न जन्मस्य किञ्चित् स्पष्टता न भवति। अस्तु, तस्य पितुः नाम यदि पश्यामः चेत् तस्य पितुः नाम भवति दत्तकः इति, तस्य पितामहः भवति सुप्रभदेवः इति। उपासकः स मुख्यरूपेण सूर्य उपासकः आसीत्, सौर सम्बन्धेन सह सम्बन्धितः आसीत्, स सूर्य उपासकः आसीत् एव। पुनश्च तस्य कृति एकमेव भवति यत् उच्यते शिशुपालवधः इति। शिशुपाल तु वयं जानीमः, शिशुपालः भवति शिशुपालमेव स्वयं श्रीकृष्णः एव तत्र किं तस्य हत्यां करोति, वधं करोति। अतः अत्र नायकः भवति श्रीकृष्णः, तत्र नायिका भवति रुक्मिणी इति। सम्पूर्णम् एतद् उपजीव्यं केन सह भवेत् इत्युक्ते महाभारतेन सह भवेत् एव। एकवारं पुनश्च स्मरणे स्थापयन्तु। समयः भवति एकादशशताब्दी। पिता दत्तकः, पितामहः भवति सुप्रभदेवः, सूर्यस्य उपासकः आसीत्। तस्य कृतिः भवति एका एव कृतिः यद् उच्यते शिशुपालवधः इति। पुनश्च नायकः श्रीकृष्णः, शिशुपालवधे नायिका रुक्मिणी भवति। तथैव तस्य शिशुपालवधे यदि वयं पश्यामः चेत् शिशुपालवधे सर्गसङ्ख्या भवति 20। अत्र पद्ये इति भवति एव 20 सर्गाः सन्ति। प्रायः श्लोकानां संख्या भवति 45 अधिक 1600 इत्युक्ते 1645। पञ्च अपि प्रक्षिप्ताः श्लोकाः सन्ति, अतः केषुचित् स्थानेषु 1650 अपि भवति एव। सर्गसङ्ख्या भवति 20, एतत् स्मरणे स्थापयन्तु एव। यथा एतस्य सर्गसङ्ख्या अस्ति 20, तथैव एकवारं भवन्तः अपि तत्र कामेण्ट् बाक्स् मध्ये लिखन्तु पञ्चमहाकाव्यानां नाम पुनश्च तत्र सर्गसङ्ख्या अपि। ये केऽपि पश्यन्ति ते सर्वे अपि अत्र स्पष्टरूपेण लिखन्तु पञ्चमहाकाव्यानां नाम पुनश्च तत्र सर्गसङ्ख्या का भवति। अत्र महाकाव्यनिमित्तं यत्किमपि आवश्यकं तत्र रसेषु एव एकः वीररसः तदपि अत्र अस्ति। वृत्तिः अस्ति शाश्वती वृत्तिः, गौडीरीत्याः कविः भवति, औजो गुणः अस्ति। एतत् मुख्यरूपेण किम् अस्ति, महाभारतीय 18 पर्वणि सन्ति, तेषु एव सभापर्व इति अस्ति। सभापर्वस्य एव किं भवति एकः एव अंशः एव भवति एव। श्रीमद्भगवत् अवतारस्यपि 10मस्कन्धेन सह एव सम्बन्धितः भवति एव। एतत् स्मरणे स्थापयन्तु। उपजीव्यमस्ति केन सह इत्युक्ते महाभारतस्य सभापर्व, पुनश्च श्रीमद्भगवत् अवतारस्य 10मस्कन्धेन सह एतस्य सम्बन्धः भवति। माघस्य संक्षिप्तपरिचयः एकवारं भवन्तः प्राप्तुम् अर्हन्ति। मुख्यरूपेण सः सूर्यस्य एव उपासकः आसीत्। माघः बहूनां शास्त्राणामपि विद्वान् आसीत् एव। अतः यदि बहुशास्त्रेषु निपुणः न भवति तर्हि कदापि एतादृशं महाकाव्यं रचयितुं न सम्भवति। अतः बहुशास्त्रेषु तस्य जन्मसमयः भवति एकादशशताब्दी, बहूनां मतं भवति। तस्य एकमात्र कृतिः यद् उच्यते शिशुपालवधम् इति। तत्र सर्गसङ्ख्या भवति 45 अधिक 1600। तत्र 15 सर्गे 34 अपि प्रक्षिप्ताः श्लोकाः सन्ति इति मतं भवति एव। महाकवि माघः एव शिशुपालवधे प्रमुखरूपेण 22 छन्दानाम् एव प्रयोगः कृतवान् एव। एतत्तु
वयं तु एकछन्दमेव प्रयुक्ते एकं पद्यं रचयितुं किञ्चित् कष्टम् अनुभवामः, किन्तु 22 छन्दानाम् एव प्रयोगं कृत्वा रचनां करोति इत्युक्ते तस्य रचनाशैली कीदृशी स्यात्, सः कीदृशविद्वान् अपि स्यात्, एतेषु विषयेषु भवन्तः स्वयमेव किम् एव तत् चिन्तनं कर्तुम् अर्हन्ति एव। इदानीं शिशुपालवधस्य विषये सामान्यरूपेण जानीमः, अनन्तरं सर्गाणां विषये चर्चां कुर्मः एव। शिशुपालस्य किं शिशुपालस्य मातुः नाम भवति सुतुसुभा इति, तत्र नाम अस्ति सुतुसुभा इति। वास्तविकरूपेण किं भवति, वसुदेवस्य भगिनी द्वयं भवति, एका का अस्ति कुन्ती इति, एका अस्ति अपर एका अस्ति सुतुसुभा इति। इत्युक्ते वसुदेवस्य यत् पत्नी द्वयं क्षम्यतां भगिनी द्वयं भवति, तत्र भगिनीस्थाने पत्नी इति मुखेषु आगतमेव, एका अस्ति कुन्ती, अन्या एका अस्ति सुतुसुभा इति। तत्र सुतुसुभा इति या अस्ति तस्याः पुत्रः भवति एव शिशुपालः एव। शिशुपालमध्ये मालिनी छन्दस्य अधिकाधिकप्रयोगः अस्ति, यद्यपि 22 छन्दानाम् अत्र प्रयुक्तं भवति, तथापि 22 छन्देषु प्रमुखरूपेण कस्य छन्दस्य प्रयोगः भवति इत्युक्ते मालिनी छन्दस्य एव अधिकाधिक अत्र प्रयुक्तः भवति एव। इदानीं टीकानां विषये एव सामान्यरूपेण चर्चां कुर्मः। यथा टीकासु पश्यामः चेत् प्रमुखटीका भवति वल्लभदेवस्य एव सन्ध्यो विशोधि क्षम्यतां सन्देह विष औषधि इति, पुनश्च भरतमल्लिकस्य सुबोधटीका, मल्लिनाथस्य सर्वाङ्क्षटीका, एवं प्रकारेण बहूनां टीका भवति एव। मेघदूतस्य विषये मल्लिनाथः कां टीकां लिखितवान् तद् भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु एव। ये केपि पश्यन्ति, यदि भवन्तः एतस्य PDF इच्छन्ति टेलिग्राम् मध्ये प्रविशन्तु, तत्र उपलब्धः अस्ति, ततः भवन्तः एतदपि प्राप्स्यन्ति एव। मङ्गलाचरणं पश्यन्तु, मङ्गलाचरणं किमस्ति, श्रियपतिः श्रीमतु शासितुं जगन्निवास वसुदेवसैनी वसन्तदर्शावन्तरम् अम्बरात् हिरण्यगर्भात् भुवं मुनिहरि। एतस्य मङ्गलाचरणं भवति। अत्र मङ्गलाचरणविषये अधिकम् एव अहं न वदामि, यतोहि वास्तविकरूपेण अहं कदापि शिशुपालवद्धमपि न अधीतवान्, न विषये अधिकं चर्चां न करोमि एव। सर्गेषु एव संक्षिप्तरूपेण यतोहि अस्ति, अतः कस्मिन् सर्गे किम् अस्ति तद् भवन्तः अपि अवगन्तुम् अर्हन्ति एव। प्रथमसर्गे यदि पश्यन्ति चेत् देवर्षि नारदः प्रथमसर्गे देवर्षि नारदस्य एव द्वारिकां प्रति आगमनं, तत्र श्रीकृष्णेन सह तस्य एव किं भवति, श्रीकृष्णद्वारा तत्र नारदस्य सत्कारः भवति। नारदद्वारा शिशुपालस्य पूर्वजन्मकथा एव तत्र श्रवणं भवति, पुनश्च तस्य अत्याचाराणां विषये अपि तत्र वर्णनं भवति। इत्युक्ते प्रथमसर्गे शिशुपालस्य एव प्रमुखरूपेण किं भवति, वर्णनं भवति, तस्य पूर्वजन्मकथा, पुनश्च तस्य अत्याचारविषये अत्र वर्णनं भवति। अग्रे द्वितीयसर्गः अस्ति, द्वितीयसर्गं द्रष्टुम् अर्हन्ति। द्वितीयसर्गे श्रीकृष्ण बलराम उद्धवौ प्रति प्रेरणा, पुनश्च बलदेव शिशुपालस्य कृते युद्धं कर्तुं प्रचेष्टां करोति, किन्तु उद्धवं तत्र निराकरोति एव, तत्र प्रतिरोधं कारयति एव, युद्धं मास्तु इति। तृतीयसर्गे अस्ति, पश्यन्तु, तृतीयसर्गे अस्ति द्वारिकातः श्रीकृष्णस्य इन्द्रप्रस्थाय प्रस्थानम्। अत्र मुख्यरूपेण तत्र द्वारिका मध्ये भवति श्रीकृष्णः भवन्ति, श्रीकृष्णस्य एव कुत्र गमनं भवति, इन्द्रप्रस्थं प्रति। इन्द्रप्रस्थं भवति, तस्मिन् समये युधिष्ठिरस्य एव नगरं भवति, इन्द्रप्रस्थं प्रति तत्र प्रस्थानं भवति। चतुर्थसर्ग रैवतकपर्वतस्य वर्णनं भवति। चतुर्थसर्ग बहुत्रापि पृच्छति, रैवतकपर्वतस्य वर्णनं कस्मिन् सर्गे अस्ति, अथवा रैवतकपर्वतः केन महाकाव्येन सह सम्बन्धितः भवति। रैवतकपर्वतः मुख्यरूपेण चतुर्थसर्गे भवति, तदपि शिशुपालवधेन सह सम्बन्धितः भवति। अग्रे पञ्चमसर्गः पश्यन्तु, पञ्चमसर्गः भवति रैवतकपर्वतस्य उपरि सैन्यशिबिरस्य स्थापना इत्यादि विषये तत्र पञ्चमसर्गे अस्ति। षष्ठसर्गे यद् अस्माकं षड् ऋतवः सन्ति, षड् ऋतूनां विषये अत्र किम् अस्ति, प्रमुखरूपेण वर्णनं भवति। ऋतूनां विषये कस्मिन् सर्गे इत्युक्ते षष्ठसर्गे एव ऋतूनां विषये वर्णनं भवति। एकवारं पुनश्च स्मरन्तु, प्रथमसर्गे भवति शिशुपालस्य पूर्वजन्मवृत्तान्त अत्याचार, नारद श्रीकृष्णं प्रति वदति। द्वितीयसर्गे भवति श्रीराम बलरामं उद्धवं प्रति प्रेरणा ददाति। अग्रे पुनश्च तत्र बलरामपि तत्र किं करोति, शिशुपालेन सह युद्धं कर्तुं प्रचेष्टां करोति। तृतीयसर्गे इन्द्रप्रस्थं प्रति गमनं भवति कृष्णस्य। चतुर्थसर्गे रैवतकपर्वतस्य वर्णनं भवति। पञ्चमे सर्गे रैवतकपर्वतस्य उपरि सैन्यशिबिरस्य विषये वर्णनं भवति। षष्ठसर्गे षड् ऋतूनां विषये वर्णनं भवति। सप्तमसर्गः यदि पश्यन्ति, सप्तमसर्गे वनविहारस्य वर्णनम् अस्ति। अष्टमसर्गे जलक्रीडा,
नवमसर्गे सन्ध्या चन्द्रोदय शृङ्गारस्य विधानवर्णनम् अत्र अस्ति। सन्ध्या पुनश्च चन्द्रोदय एतयोः शृङ्गारस्य विषये वर्णनम् अत्र भवति। दशमसर्गे रात्रिविहारस्य वर्णनम् अस्ति। दशमसर्गे भवति प्रभातकालीनवर्णना एव अत्र। इत्युक्ते अत्र भवन्तः द्रष्टुमर्हन्ति इन्द्रप्रस्थाय गच्छति। इन्द्रप्रस्थं प्रति गमनसमये रैवतकपर्वतं पुनश्च षड् ऋतुः भवति, वनविहार, जलक्रीडा, सन्ध्या, रात्रि, प्रातःकाल एतेषु विषयेषु मुख्यरूपेण अत्र प्राकृतिकविषये अपि वर्णनं भवति एव। अग्रे द्वादशसर्गे श्रीकृष्णस्य पुनः प्रस्थानं भवति। अत्र प्रमुखरूपेण यमुनानद्याः विषये वर्णनम् अस्ति। त्रयोदशसर्गे श्रीकृष्णपाण्डवयोः मेलनं भवति। चतुर्दशसर्गे युधिष्ठिरद्वारा राजसूययज्ञस्य एव कृते प्रस्तावः भवति। पुनश्च तत्रैव पञ्चदशसर्गे शिशुपालः कोपितः भवति, क्रोधितः भवति। षोडशसर्गे शिशुपालस्य दूतस्य अभिभाषणं, तत्र याक्षकेः उत्तरं, शिशुपालस्य पराक्रमस्य वर्णना, एतेषु विषये तत्रैव वर्णनं भवति एव। एते विषये कुत्र वर्णनम् इत्युक्ते शिशुपालस्य दूतस्य अभिभाषणं, पुनश्च सात्यकेः उत्तरं, शिशुपालस्य पराक्रमस्य वर्णना, एतेषु विषयेषु षोडशसर्गे भवति एव। सप्तदशसर्गे इदानीम् अवशिष्टचत्वारः सर्गाः एव सन्ति। सप्तदशसर्गे श्रीकृष्णस्य नृपाणां कोपवर्णना अस्ति। अष्टादशसर्गे सेनयोर्मध्ये युद्धप्रचलनं भवति। नवदशसर्गे विचित्रयुद्धस्य वर्णनं भवति। विंशतिसर्गे शिशुपालस्य वधः भवति। विंशतिसर्गे किं भवति? श्रीकृष्णशिशुपालयोः मध्ये शस्त्रयुद्धं भवति, दिव्यास्त्रयुद्धं भवति। परवर्तिसमये शिशुपालस्य अपशब्देन श्रीकृष्णः अत्यन्तः कुपितः भवति। परवर्तिसमये सुदर्शनचक्रद्वारा शिशुपालस्य एव शिरश्छेदनं करोति। एतदेव भवति सप्तदशसर्गः। सप्तदशसर्गे शिशुपालस्य मृत्युः भवति। एतेन एव शिशुपालवधमहाकाव्यस्य समाप्तिः भवति एव। एतदेव आसीत् एव वास्तविकरूपेण शिशुपालवधस्य एव संक्षिप्तपरिचयः इति। सर्गाणां विषये कदाचित् प्रश्नः भवितुमर्हति, तदर्थमेव एतद् वयम् अद्य कृतवन्तः। आशा करोमि भवन्तः अपि सकुशलं तद् सत्रं दृष्टवन्तः। मिलामः अग्रिमसत्रे। तावत्पर्यन्तं विरमामि। पुनः प्रातः मिलामः। जयतु भारतं, वदतु संस्कृतं। वन्दे मातरं। धन्यवाद। शुभरात्रि।